इदानीं प्रथमतः संस्कृत साहित्य विषये एवं संस्कृत काव्य प्रपंच विषये केचन विषयाः मया पीठिका रूपेण प्रस्तूयन्ते। तत्र यदा कदा वा यस्य कस्यापि प्रश्नः भवति चेत् अवश्यं हस्तम् उत्थाप्य प्रश्नं प्रष्टुं प्रभवन्ति भवन्तः। अनन्तरमपि तत्र प्रश्नोत्तरस्य अवकाशः वर्तते। इदानीं भवतः सर्वानपि दृष्ट्वा मम मनसि एवं प्रतिभाति यत् भवन्तः सर्वेपि संस्कृतभाषायां निपुणाः वर्तन्ते, अपि च भवत्सु संस्कृत अध्ययनार्थं तीव्रतमा आसक्तिः वर्तते। अतः भवताम् आसक्तेः परिपूर्तिः यथा स्यात् तथा अहं यथाशक्ति रघुवंशस्य षष्ठसर्गपाठनव्याजेन भारतीयसंस्कृतेः अनेकान् विषयानपि प्रबोधयितुम् इच्छामि। प्रथमतः अस्माभिः इदं ज्ञेयं, रघुवंशं नाम काव्यम्। काव्यं नाम किम् इति प्रश्नः समुदेति। काव्यं नाम कवेः कर्म इति प्रथमं ज्ञातव्यम् अस्माभिः। कवि कर्म तत् यत् कविना क्रियते तत् काव्यम् इति उच्यते। तर्हि कविः नाम कः इति प्रश्नः क्रियते चेत् संस्कृतभाषायाः इदं वैशिष्ट्यं वर्तते यत् यस्य कस्यापि पदस्य अर्थः अस्माभिः ज्ञातव्यश्चेत् प्रथमतः तत्र धातुः कः, प्रत्ययः कः, कुतः इति चेत् सर्वं धातुजमाः शकटस्य तोकम् इति काचन उक्तिः वर्तते। संस्कृतभाषायाम् इदं वैशिष्ट्यं वर्तते यत् प्रायः सर्वमपि संस्कृतभाषीयं पदं धातुना एव उत्पन्नं भवति। अत एव शकटस्य तोकम् इति शाकटायनः इति कोऽपि महर्षिः आसीत्, सः अब्रवीत् सर्वं धातुजम्। संस्कृतभाषासम्बद्धं सर्वमपि पदं धातुना समुत्पन्नम्, अपि च सर्वं धातुजमाः पाणिनिः इत्यपि उक्तिः वर्तते। उभयमपि समानार्थकं, वक्ता अन्यः तावत्। एवञ्च तत्र धातुः इति चेत् कीदृशधातुः इति चेत् तत्र धातुपाठः पाणिनिमहर्षिणा कृतः, भू एधा इत्येवं रीत्या। एतेषां धातूनाम् अर्थाः भीमसेनाचार्यः इति केनचित् महाविदुषा ज्ञानिना रचिताः। भूसत्तायाम् एधवृद्धौ चरगतिभक्षणयोः डुकृङ्करणे इत्येवं रीत्या। एवं तत्र धातुः अनन्तरं प्रत्ययः इति एताभ्याम् अंशाभ्यां कस्यचन पदस्य अर्थः निर्णीयते। यथा इदानीं रामः इति किञ्चित् पदं वर्तते, रामः इति शब्दस्य कोऽर्थः इति चेत् रामनामा कश्चित् पुरुषः, यः दशरथस्य पुत्रः, रामायणे तत्र प्रधानपात्रभूतः इत्येवमादिरीत्या अस्माभिः व्याख्यानं क्रियते। परन्तु रामः इति शब्देन अथवा राम इति प्रातिपदिकेन बोध्यमानः अर्थः कः इति चेत् तदानीम् अस्माभिः तत्र किं कर्तव्यं भवति, अस्य विश्लेषणं कर्तव्यं भवति। आङ्ग्लभाषायाम् इदम् एटिमलाजिकल् डिरैवेशन् इति उच्यते। विश्लेषणं क्रियते चेत् रमुक्रीडायाम् इति धातोः घञ् प्रत्यये रामः इति रामा इति प्रातिपदिकं सिद्ध्यति। तदुपरि तत्र विविधप्रत्ययानां सुप्रत्ययानां योजनेन रामः रामौ रामाः इत्येवमादिरूपाणि भवन्ति। एवञ्च प्रकृते रामः इति शब्दस्य कोऽर्थः
इति चेत् रमो क्रीडायाम् इति रमो इति धातुः तस्य अर्थः क्रीडा इति तदुपरि घं इति प्रत्ययः यदा योज्यते तदानीं राम इति शब्दः सिद्ध्यति इति चेत् अत्र तात्पर्यं किं चेत् रमन्ते योगिनः यस्मिन् इति रामः अथवा रमयति इति रामः यस्य ध्यानेन योगिनः अत्यन्तम् आनन्दम् अवाप्नुवन्ति तादृशपुरुषः रामः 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 इति उच्यते अथवा यः स्वभक्तान् रमयति आनन्दयति सः रामः इति उच्यते इति रामशब्दस्य निर्वचनम् अस्माभिः एवं सर्वेषामपि शब्दानामपि निर्वचनं प्रायेण वर्तते एतादृशाः शब्दाः व्युत्पन्नशब्दाः इति उच्यन्ते संस्कृतभाषा केषाञ्चन शब्दानाम् एवं रीत्या व्युत्पत्तिर्न भवति यथा पुस्तकम् इति अत्र धातुः कः प्रत्ययः कः इति चेत् एवं रीत्या व्यत्यासः न ज्ञातुं शक्यते अथवा विभागः न ज्ञातुं शक्यते तदानीम् एते शब्दाः अव्युत्पन्नशब्दाः इति व्याकरणशास्त्रे उच्यन्ते तदानीं तत्र अव्युत्पन्नप्रातिपदिकम् इति उच्यते कुतः इदं मया एतावद्विस्तरेण उक्तम् इति चेत् यदा अस्माभिः काव्यं पठ्यते तदानीं साकमेव व्याकरणस्य ज्ञानमपि अवाप्तव्यं भवति व्याकरणस्य मूलभूताः अंशाः काव्यपाठनावसरे एव विशेषतः ज्ञापयितुं शक्यन्ते अतः उभयमपि अस्माकम् अत्यन्तम् आवश्यकं तत्कारणात् व्याकरणांशाः अपि अत्र साकमेव पाठ्यन्ते एवञ्च काव्यं नाम किम् इति चेत् कवृ वर्णने इति निष्पन्नात् कविशब्दात् प्रत्ययविशेषे योजिते सति काव्यम् इति कवेः कर्म काव्यम् कविना यत् क्रियते तत् काव्यम् तर्हि कविना तत्र आहारः क्रियते तत्र कविना गमनागमनादिकं क्रियते तत्सर्वमपि काव्यं वा इति प्रश्नः आगच्छति तथा नास्ति कविः नाम कः इति चेत् कवृवर्णने यः सम्यक् स्वदृष्टम् अंशं वर्णयितुं प्रभवति वर्णयितुं प्रभवति चेत् कथं वर्णयितुं प्रभवति इदानीम् अहमपि किञ्चित् वर्णयामि अहं कविः भवामि वा लोके बहवः जनाः बहून् विषयान् वर्णयन्ति यथा अस्माकं गृहे विद्यमाना माता वा पत्नी वा भगिनी वा किञ्चित् वर्णयति एवमेतद्वर्तते एवम् एतद्वर्तते इति यथा काफी इति वर्तते काफी अत्यद्भुता आसीत् अत्यद्भुतम् आसीत् अद्य अथवा चायं टी अत्यद्भुतम् आसीत् इति उच्यते ओ बहु तत्र एवं तस्य गन्धः अपि समीचीनः आसीत् रुचिः अपि समीचीना आसीत् वर्णः अपि समीचीनः आसीत् इति एवं वर्णनं क्रियते चेत् सा कविर्भवति वा इति चेत् तथा नास्ति कः का वा कविशब्देन गृहीतुं शक्यते इति चेत् तादृशवर्णनात् कोऽपि चमत्कारः भवेत् यः सहृदयैः आह्लादयितुं शक्यते ओ अद्भुतं वर्तते इति सहृदयाः इति आङ्ग्लभाषायां तादृशीयस् इति उच्यते तत्र ये सहृदयाः के इति चेत् ये तत्र एकस्मिन् काव्ये वा नाटके वा अन्यस्मिन् वा ग्रन्थे विद्यमानं अथवा नाट्ये वा विद्यमानं स्वारस्यं सम्यक् गृहीत्वा तस्मात् आनन्दं प्राप्तुं शक्नुवन्ति ते सहृदयाः सहृदयाः इति उच्यन्ते तादृशसहृदयानां मनसि यः यदा आह्लादः जन्यते तदानीमेव तत् काव्यम् इति उच्यते अतः तत्र सर्वेपि चेत् लोके साधारणजनाः यथा अस्माकं गृहे कर्मकरः कोऽपि आगच्छति सोऽपि वर्णयति ओ एवम् अत्र एवमासीत् तत्र इदानीं ट्राफिक् जाम् एवमासीत् इति अथवा तत्र आगमनसमये कोऽपि कापि घटना संवृत्ता चेत् तद्वर्णयति तत्सर्वं काव्यं भवति वा चेत् न सः कदाचित् बहु उत्तमरीत्या वर्णयेत् तथापि तत् काव्यम् इति नोच्यते कुतः तत्र इतरेपि अंशाः इतोपि बहवः अंशाः आवश्यकाः भवन्ति कीदृशाः अंशाः इति चेत् तत्र
काव्य प्रकाशः इति एकः अद्भुतः ग्रन्थः वर्तते यः काव्यविषयं सर्वमपि विस्तरेण प्रतिपादयति। मम्मटाचार्यः इति कश्चन महान् काव्यज्ञः काव्यशास्त्रज्ञः तस्य प्रणेता, सः वदति काव्यं यशसे अर्थकृते शिवेतरक्षतये सद्यः परनिर्वृतये कांतासंहितया उपदेशयते। काव्यं नाम तत् यत् एतादृश पंचगुण विशिष्टम्। मया किञ्चित् श्लोकः कश्चन श्लोकः लिख्यते चेत् अथवा किञ्चन गद्यं लिख्यते चेत् तत् काव्यं न भवति। तत्र एते पंच अंशाः यदा वर्तन्ते तदानीमेव तत् काव्यं काव्यम् इति वक्तुं शक्यते। तत्र काव्यस्य प्रयोजनं किम् इति चेत् एतानि पञ्चप्रयोजनानि तत्र भवेयुः। तत्पूर्वं काव्यम् इत्यस्य डेफिनिशन् लक्षणं किम् इति यदि वयं पृच्छामः एकैकैः काव्यशास्त्रज्ञैः एकैकं विवरणम् अत्र दत्तं वर्तते। यथा मम्मटः वर्तते शब्दार्थौ सहितौ काव्यम्। शब्दार्थयोः यत् साहित्यं सहितयोः भावः साहित्यम् इति उच्यते चेत् शब्देपि सौष्ठवं भवेत् अर्थेपि सौष्ठवं भवेत्। एवं तेन तत्र अत्यन्तसहृदय आह्लादक अर्थाः अथवा सहृदय आह्लादनयोग्याः विषयाः प्रतिपादिताः भवेयुः। तादृशं यत् तदेव काव्यं, तदेव शब्दार्थौ सहितौ काव्यम्। अन्यः काव्यशास्त्रज्ञः अभिप्रैति तत्र रमणीयार्थप्रतिपादकशब्दः काव्यम्। यः शब्दः चेत् शब्दः इत्येतत् एकः शब्दः इति नार्थः, शब्दसमूहः इत्यर्थः। यः शब्दसमूहः रमणीयम् अर्थं सम्यक् प्रतिपादयति सः काव्यशब्देन व्यपदिश्यते, काव्यशब्देन प्रतिपाद्यते। एवं काव्यशब्दस्यैव बहूनि विवरणानि वर्तन्ते। एवं काव्यप्रयोजनम् इति यदि वयं स्वीकुर्मः तदानीं तत्र पञ्चप्रयोजनानि भवन्ति। काव्यं यशसे अर्थकृते शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंहितया उपदेशयुजे। काव्येन तत्र लौकिकमपि प्रयोजनं भवति, पारमार्थिकमपि प्रयोजनं भवति। तत्र लौकिकप्रयोजनम् आदौ द्वयमुच्यते। वयं सर्वे इदानीम् अस्मिन् लोके स्मः, अस्मिन् लोके यस्य प्रयोजनं वर्तते तदेव खलु अस्माकं प्रधानम्। अतः प्रथमं तत्र प्रथमं प्रयोजनं किम् इति चेत् काव्यं यशसे। इदानीं कालिदासो वा भवतु, व्यासो वा भवतु, वाल्मीकिर्वा भवतु, माघो वा भवतु, भवभूतिर्वा भवतु, एते प्रसिद्धाः कवयः कथं जाताः इति चेत् अत्यन्तरमणीयकाव्यप्रतिपादनात् एते प्रसिद्धाः जाताः। अतः काव्यस्य प्रयोजनम् तत्रापि उत्तमकाव्यस्य इति योजनीयम्। उत्तमकाव्यस्य प्रयोजनं किम् इति चेत् यशः, कीर्तिः। कालिदासः कीदृशः? दिगन्तविश्रान्तकीर्तिः सः। प्रायः तस्य अवसानानन्तरम् इदानीं वर्षद्वयसहस्रम् अथवा द्विसहस्रवर्षाणि अतीतानि, इदानीमपि अस्माभिः तस्य काव्यानि पठ्यन्ते, इदानीमपि तस्य यशः अस्माभिः गीयते, तस्य कीर्तिः अस्माभिः बहुधा प्रशंस्यते। कस्मात् कारणानि चेत् तत्र उत्तमकाव्यनिर्माणम्, अतः काव्यं यशसे। केषाञ्चित् मनुष्याणां काव्यम् अर्थकृते, अर्थः इति धनम्। प्राचीनकाले पण्डिताः कवयः विशिष्य तत्र राजगृहे राजसभासु व्यराजन्त। अत एव उच्यते विनाश्रया न शोभन्ते पण्डिता वनिता लताः। एतेषां सर्वेषामपि आश्रयः अत्यन्तम् आवश्यकः।
इति चेत् आङ्ग्लभाषायाम् इति चेत् उच्यते चेत् पेट्रनेज् वितौट् पेट्रनेज् दे विल् नाट् पण्डिताः चेत् तत्र शास्त्रपण्डिताः अपि पण्डिताः पण्डितशब्देन उच्यन्ते काव्यपण्डिताः कवयः अपि पण्डितशब्देन उच्यन्ते अतः तत्र विशेषतः यथा कालिदासः भोजराजस्य आस्थाने आसीत् इति उच्यते बाणभट्टः एतादृशराज्ञः आस्थाने आसीत् एवं भवभूतिः एतादृशराज्ञः आस्थाने आसीत् श्रीहर्षः तत्र ताम्बूलद्वयम् आसनं च लभते यः कान्यकुब्जेश्वरात् यः साक्षात् कुरुते समादिषु परब्रह्मप्रमोदार्णम् इति स्वयं श्रीहर्षः महाकविः महापण्डितश्च महातर्कपण्डितश्च सः स्वस्य विषये किं वदति ताम्बूलद्वयम् आसनं च लभते यः कान्यकुब्जेश्वरादि वदति कन्याकुब्जस्य राजा यः वर्तते तस्य आस्थाने अहं ताम्बूलद्वयं लभामि एवम् आसनं च लभामि इति तत्र अत्यन्त गर्वेण वदति चेत् सः तादृशः आसीत् अतः तत्र रायल् पेट्रनेज् इति पूर्वम् इदानीं मैसूरुराज्ञामपि कालेपि तथा आसीत् एवम् इतः पञ्चाशत् अथवा एकशतवर्षात् पूर्वतनकालपर्यन्तमपि तत्र पण्डिताः कवयः अपि राजभिः पोषिताः आसन् अतः तत्र विनाश्रया न शोभन्ते पण्डिताः वनिताः लता पण्डिताः अपि आश्रयं विना न शोभन्ते वनिताः अपि यदा एकाकिन्यः तिष्ठन्ति तदानीं तेषां शोभा नास्ति अत एव रामायणे उच्यते भर्ता नाम परं नार्या भूषणं भूषणादपि परभूषणादपि भूषणं भार्य वनितायाः भर्ता एव भवति एवं लता अपि लता नियमेन अन्यं वृक्षं वा अन्यं तरुम् अवलम्ब्यैव रोहति अतः तत्र एते कवयः विशेषतः राजसभासु आसन् कदाचित् राज्ञां वर्णनमपि कृत्वा ते धनादिकं प्राप्तवन्तः अतः अर्थकृते इति काव्यं यशसे अर्थकृते इति इदं द्वयमपि लौकिकप्रयोजनं पारमार्थिकं प्रयोजनं किम् इत्येतत् यशसे अर्थकृते काव्यं यशसे अर्थकृते शिवेतरक्षतये एतेन काव्येन सर्वमपि सम्पत् वर्धते कीदृशं सम्पत् इत्येतत् आध्यात्मिकं सम्पत् शिवेतरत् शिवं नाम यत् अस्माकं मङ्गलावहं कल्याणावहं तत् शिवम् इति उच्यते श्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् इति शिवशब्दस्य मङ्गलार्थत्वं वर्तते शिवेतरते चेत् अमङ्गलं यत् तत्सर्वं काव्यस्य श्रवणेन काव्यस्य रचनेन काव्यस्य श्रवणेन द्वय उभयथापि वर्तते अतः अमङ्गलस्य निवृत्तिः स्यात् मङ्गलस्य प्राप्तिः स्यात् तदर्थमेव काव्यं रचनीयं श्रवणीयं च इति अतः शिवेतरक्षतये काव्यम् अत्यन्तम् उपयुक्तं भवति अतः काव्यस्य प्रयोजनं रचयितुर्वा भवतु श्रोतुर्वा भवतु शिवेतरक्षतिः अत्यन्तं प्रधानम् अतः शिवं नाम मङ्गलं शिवेतरत् अमङ्गलम् शिवेतरस्य अमङ्गलस्य क्षतिः नियमेन स्यात् अतः अनिष्टनिवृत्तिः स्यात् इष्टप्राप्तिरपि स्यात् एवं शिवेतरक्षतिपूर्वक सद्यः परनिर्वृतये सद्य एव तत्र किं भवति इत्युक्ते परनिर्वृतिः भवति परस्य प्राप्तिः भवति परः इति चेत् कोऽर्थः परः इति शब्दस्य परमात्मा इत्यर्थः एकः अर्थः परः इति शब्दस्य सर्वोत्कृष्टं किञ्चित् इत्यर्थः सर्वोत्कृष्टं किम् इत्युक्ते परमात्मा अथवा तादृशपरमात्मनः स्थानं सान्निध्यं परमपदम् इति उच्यते पद्यते गम्यते इति पदम् इति परमपदं तदपि परशब्देन उच्यते इति परनिर्वृतये अनिष्टनिवृत्तिः स्यात् अनिष्टं नाम किम् अस्माकं पापानि सर्वाण्यपि अनिष्टानि
पापनिवृत्तिपूर्वकं तत्र इष्टप्राप्तिः परमात्मप्राप्तिः स्यात्। अतः सद्यः परनिर्वृत्तये। अनन्तरम् एकम् अत्यन्तं प्रधानं प्रयोजनं कान्तासम्मिततया उपदेशयुजे। तत्र सम्मितम् इति केचन सम्मितम् इति शब्दम् अनुक्त्वा संहितम् इति उच्यन्ते वदन्ति, तत् न युक्तम्। सम्मितम् इति सम्मितम् इत्येतत् प्रोक्तम् अथवा उच्यमानम् इत्यस्मिन् अर्थे सम्मितशब्दः उपयुज्यते। तत्र लोके वयं विविधानि सम्मितानि पश्यामः। तत्र प्रभुसम्मितम् इति उच्यते, मित्रसम्मितम् इति उच्यते, अनन्तरं कान्तासम्मितम् इति उच्यते। प्रभुसम्मितम् इति चेत् कोऽर्थः इति चेत् राजाज्ञा प्रभुसम्मितम् एवं कर्तव्यम् इति चेत् कोऽर्थः तत्र इट् इस् फोर्स्ड् अपान् यू, तत्र तत् उल्लङ्घयितुं न शक्यते। राजाज्ञावदनुल्लङ्घनीया इति तत्र प्राचीनग्रन्थेषु लिखन्ति। अद्यत्वे यदि अस्माभिः किञ्चित् वक्तव्यम् एतत् समानतया, इट्स् एन् आर्डर् आफ् दि हैयेस्ट् कोर्ट् आफ् दि लेण्ड्, इट्स् एन् आर्डर् आफ् दि सुप्रीम् कोर्ट्, सर्वोच्चन्यायालये एवं तत्र निर्णयः दत्तः, अतः तदनुगुणतया एव वर्तितव्यम्, अनुल्लङ्घनीयं तत्। अद्यत्वे तस्यापि उल्लङ्घनं भवति इति विषयः अन्यः। यथा सौकर्यं तस्य अर्थम् एते कुर्वन्ति, यथा सौकर्यम् अनुतिष्ठन्ति, स विचारः। परन्तु इन् प्रिन्सिपल् इति उच्यते खलु, तद्वत् तत्र प्रभुसम्मितम् इति चेत् तत्र किं यथा तत्र राज्ञः आज्ञा भवति अनुल्लङ्घनीया, एवम् अस्माकम् इष्टं वा भवतु अनिष्टं वा भवतु अस्माभिः तत् अनुसर्तव्यमेव, तत्र द्वितीयो मार्गः नास्ति इति तत् प्रभुसम्मितं प्रभुसम्मितम् इति उच्यते। द्वितीयप्रकारः मित्रसम्मितम् इति, अस्माकम् अतीव निकटवर्ती सुहृत् कोऽपि अस्ति चेत् कृपया एवं प्रियतां भोः इति उच्यते चेत् तदानीम् अस्माभिः प्रायेण किञ्चिदिव आभिमुख्येन श्रूयते, तदानीं तत् मित्रसम्मितं मित्रसम्मितम् इति उच्यते। तृतीयं तावत् कान्तासम्मितम्, तत्र प्रियतमा प्रेयसी काचिद् वर्तते अथवा पत्नी वर्तते चेत्, पत्न्या किञ्चित् उच्यते चेत् अस्माभिः तत् सर्वथा न उल्लङ्घ्यते एव इति उत्सर्गनियमः इदं सर्वं। सर्वस्यापि अपवादः, सर्वे नियमास्सापवादाः इत्यत्र उक्तिः प्रसिद्धा एव वर्तते। परन्तु प्रायेण कान्तया किञ्चित् उच्यते चेत् कान्तः तं न उल्लङ्घति। एवं कान्तया कथम् उच्यते? अनुनयेन उच्यते, प्रीत्या उच्यते, प्रेम्णा उच्यते। तदानीम् अत्यन्तं विरुद्धमपि मनुष्यः अनुष्ठातुम् उद्युक्तः भवति। यथा रामायणे अस्माभिः श्रूयते, अयोध्याकाण्डे प्रारम्भे यदा दशरथः कैकेयी समीपम् आगच्छति, श्वः रामस्य ज्येष्ठपुत्रस्य यौवराज्याभिषेकः निश्चितः अस्ति इति महान्तं सन्तोषम् अनुभवन् कैकेय्याः समीपम् आगच्छति। तदानीं कैकेयीं प्रति वदति, अवध्यो वध्यतां को वा, वध्यः को वा विमुच्यताम्। इदानीमहं तादृश मनस्थितौ अस्मि, भवत्या उच्यते चेत् यस्य वधशिक्षा अथवा तत्र अवध्यः कोऽपि वधार्हः सर्वथा नास्ति, सः अवध्यश्चेत् उच्यतां, झटिति तस्य वधाज्ञां दास्यामि। अथवा वध्यः को वा विमुच्यताम्, वधार्ह अपराधं कृतवान् कोऽपि अस्ति चेत् तस्य विमोकः कर्तव्यश्चेत् उच्यतां, झटिति तस्य विमोकः करोति इति चेत् कान्तासम्मितं तादृशं भवति। यथा तस्य सर्वथा अनिष्टमपि किञ्चित् सः अत्यन्तप्रेम्णा अत्यन्तप्रीत्या कर्तुं प्रभवति इति कान्तासम्मितं कान्तोपदेशः। अत्र वेदैः अत्र बहु सम्यक् वर्तते, इदं सर्वम् अस्माभिः ज्ञेयं, भारतीयसंस्कृतेः वैशिष्ट्यं कीदृशं वर्तते। वेदैः
अपि आज्ञाः दीयन्ते अस्माभिः सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धर्माहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः सत्यान् न प्रमदितव्यं धर्मान् न प्रमदितव्यम् इति एवम् आप्सुमूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् इत्येवमादिरीत्या तत्र बह्व्यः आज्ञाः दीयन्ते एतादृशाः आज्ञा एतादृश्यः आज्ञाः तत्र प्रभुसंमितं प्रभुसंमितम् इति उच्यन्ते यथा राजाज्ञावति चेत् वेदैः याः आज्ञाः दीयन्ते ताः प्रभुसंमितम् इति उच्यन्ते इति चेत् सत्यं वद धर्मं चर तत्र स्वरेणैव ज्ञातुं शक्यन्ते यो अनुल्लङ्घनीय आज्ञा यद्यपि प्रत्ययम् अस्माभिः उल्लङ्घ्यते एव उल्लङ्घ्यन्त एव इमाः आज्ञाः तथापि तादृशस्वरेण किं ज्ञायते उल्लङ्घन अनर्हाः एताः आज्ञाः अतः वेदे वेदे दीयमाना आज्ञा अथवा वेदे प्रतिपाद्यमाना आज्ञा प्रभुसंहिता इति उच्यते अनन्तरं स्मृतयः वेदोक्तार्थः स्मर्यते इति स्मृतिः तादृशस्मृतिभिः दीयमानाः आज्ञाः कीदृशाः इति मित्रसंहितरूपाः इति चेत् तत्र एतावत् आङ्ग्लभाषायां फोर्स्फुलि इति उच्यते खलु स्मृतिषु दीयमानाः आज्ञाः न एतावत् फोर्स्फुल् वर्तन्ते एवं कठिनाः न वर्तन्ते एवं क्रियते चेत् एवं भवति एवं क्रियते चेत् एवं भवति एवं क्रियते चेत् एवं भवति इति उच्यते अतः स्मृतिषु दीयमानाः आज्ञाः मित्रसंहितम् इति उच्यन्ते अत्र किञ्चित् किञ्चित् व्यत्यासः स्यात् बेड बेड क्लासिमान्ति अनन्तरं कान्तासंहितं काव्येषु ये उपदेशाः दीयन्ते ते तावत् कान्तासंहितरूपेण भवन्ति इति चेत् अत्यन्त अनुनयेन अत्यन्तप्रेम्णा अत्यन्त प्रीत्या इमा एते उपदेशाः दीयन्ते तत्रापि साक्षात् उपदेशः न दीयते तत्र कथाः उच्यन्ते तादृशकथानां श्रवणेन ओहो रामादिवद् वर्तितव्यं न रावणादिवत् पश्यन्तु रामः साक्षात् मर्यादापुरुषोत्तमः एवं कृतवान् रावणः एवं कृतवान् तस्मात् तेन अनिष्टं प्राप्तम् रामः एवं कृतवान् तेन इष्टं प्राप्तम् अतः रामादिवत् वर्तितव्यं न रावणादिवति इत्येतादृशज्ञानं स्वत एव अस्माकं जायते तथा उपदेशः क्रियते काव्यैः अतः तत्र कान्तासंहिततया उपदेशयुजे इति कान्तासंहितरूपेण उपदेशः क्रियते काव्येन एवं तत्र साक्षादुपदेश अदानेन प्रायेण साक्षादुपदेशः दीयते चेत् किं भवति किञ्चित् रटति अयम् एवं कुरु एवं कुरु एवं कुरु इति किं वा कर्तुं शक्यते कियद्वा कर्तुं शक्यते अस्माभिः अस्मिन् काले सर्वम् अन्याय्यं संवृत्तम् एवं सति अस्माभिः कथं वा धर्माचरणं कर्तुं शक्यते कथं वा तत्र सत्यस्यैव कथनं युज्यते इत्येवं रीत्या मनसि भवेत् परन्तु काव्यानां सम्यक् पठनेन किं भवति इति चेत् काव्ये एवम् उक्तं कथञ्चित् अस्माभिः यथाशक्ति धर्माचरणं कर्तव्यं यथाशक्ति सत्यं सत्यमेव वक्तव्यम् इति एवं रीत्या अस्माभिरेव यथा न ज्ञायते तथा अन्तः किञ्चिदिव चोदना भवति एवं क्रियते एवं कर्तव्यम् परन्तु तत्रापि अन्तः कोऽपि संस्कारः आवश्यकः सर्वेषामपि न भवति येषां वास्तवतया तादृशसंस्कारः वर्तते तेषां मनसि भवति भोः अत्र एवं रघुवंशे कालिदासेन उक्तं खलु कथञ्चित् कदाचिद्वा अस्माभिः अस्य अनुसरणं कर्तव्यं कदाचिद्वा एतेषाम् अनुसरणेन अत्र उक्तानां विषयाणाम् अनुसरणेन किं वा प्रयोजनं भवति पश्यामः इत्येवं रीत्या अस्माकं मनसि कापि भावना स्वयम् उपतिष्ठेत्
उत्तिष्ठे तादृश कार्यम करोति काव्यम अतः कांता संहितया उपदेश काव्य प्रयोजना कुतः मया इदं सर्वं पीठिकारूपेण उच्यते चेत् काव्यम् इत्येकं तत्र अत्यन्त समुद्रसदृशम् अत एव तत्र उच्यते अपारे काव्यसंसारे कविरेकः प्रजापतिः कविः साक्षात् परमात्मतुल्यः इति उच्यते नकारान्तरेण उच्यते चेत् प्रथमतः परमात्मा एव प्रथमकविः इत्यपि वर्तते तं विषयम् अनन्तरं वदामि परन्तु अत्र किमुच्यते इत्युक्ते अपारे काव्यसंसारे कविरेकः प्रजापतिः यदा वयं काव्यस्य प्रवेशं कुर्मः तदानीं वयम् अस्माभिः ज्ञायते ओहो इदं काव्यं कीदृशम् इति चेत् तत्र महास तत्र समुद्ररूपं वा भवतु अथवा काव्यप्रपञ्चः इति उच्यते काव्यमेव एकः महाप्रपञ्चः तत्र यदा अस्माभिः अन्तः गम्यते ओ महाविश्वसदृशम् इदं काव्यम् इति ज्ञायते तत्रापि विशिष्य रामायणं वा महाभारतं वा यदा अस्माभिः प्रविश्यते तदानीं वयं तत्र यथा गहने वने अन्तः गच्छन्तः अस्मानेव वयं वि लूस् अवर् सेन्स् इति आङ्ग्लभाषायाम् उच्यते अस्मानेव वयं विस्मरामः स्वात्मानमपि विस्मरामः वयम् ओ कुत्र कुत्र स्मः इति किमपि न ज्ञायते खलु विशिष्य तत्र योगिभिः काव्यस्य आस्वादनेन साक्षात् समाधिस्थितिरेव प्राप्यते तदानीं स्वस्यैव विस्मरणं भवति अतः तत्र काव्यः काव्यम् एकप्रपञ्चरूपं महाप्रपञ्चरूपम् अथवा समुद्ररूपम् इत्यपि उच्यते रघुवंशादिकाव्येषु अपि तथा अनुभवः जायते विशिष्य रामायणे तु अनुभवः जायते एव तथा रामायणपारायणं सम्यक् अस्माभिः अर्थानुसन्धानसहितं क्रियते चेत् अवश्यं तादृश अनुभवः प्राप्यते एवं महाभारतस्य अनुसन्धानं क्रियते चेत् तत्र तु न वक्तव्यमेव एकलक्षाधिकश्लोकाः वर्तन्ते यदा अस्माभिः अत्यन्तप्रीत्या गौरवेण महाभारतस्य अध्ययनं क्रियते चेत् तदानीं तस्य अनुभवः एव अत्यन्त अन्यादृशो भवति तत्र शब्दाः एव न सन्ति तादृश अनुभवस्य वर्णनं कर्तुम् अतः अपारे काव्यसंसारे कविरेकः प्रजापतिः इति उच्यते इति एकः अंशः अस्माभिः ज्ञातव्यः एवम् अस्माभिः काव्यस्य विषये तत्र काव्यस्य इतिहासं वयं पश्यामश्चेत् प्रथमकविः कः प्रथमकाव्यं किम् इति चेत् तत्र संस्कृतसाहित्यम् इति यदा वयं स्वीकुर्मः संस्कृतसाहित्ये तावत् प्रकारद्वयं भवति एकं तावत् वैदिकसंस्कृतसाहित्यम् इति अपरं तावत् लौकिकसंस्कृतसाहित्यम् आङ्ग्लभाषायाम् आधुनिकाः इदं वेदिक् लिटरेचर् वेदिक् सैन्स्कृत् लिटरेचर् एवं क्लासिकल् सैन्स्कृत् लिटरेचर् इति एवं विभागं कुर्वन्ति तत्र वेदाः इति चेत् संहिता ब्राह्मणम् आरण्यकम् उपनिषदः इति वेदे विभागः वर्तते एतादृशभागचतुष्टये विशिष्टः वेदः तत्र वैदिकसाहित्यम् इति उच्यते तदनु रामायणभारतादिकं रामायणभारतादिकम् आरभ्य इदानीन्तनकालपर्यन्तं यत् संस्कृतसाहित्यं वर्तते तत् लौकिकसंस्कृतसाहित्यम् इति उच्यते तत्र उभयोरपि साहित्ययोः अत्यन्तं प्राधान्यं वर्तते तत्र वैदिकसंस्कृतसाहित्यदृष्ट्या प्रथमं काव्यं किम् इति चेत् वेद एव प्रथमं काव्यम् आदिकविः कः इति साक्षात् परमात्मा एव आदिकविः अत एव भगवद्गीतायां कविं पुराणं मनुषासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् श्रीकृष्णः श्रीमन्नारायणः एव प्रथमः कविः स एव तत्र वेदानां वेदाख्यकाव्यानां कर्ता इति एकः अभिप्रायः वर्तते तार्किकाणां परमात्मा एव वेदकर्ता इति इतरेषां तु वेद उपदेष्टा इति वेदस्य कर्ता न कोऽपि वर्तते वेदः अपौरुषेयः अथ वेदोपदेष्टा परमात्मा
इति उपनिषत्सु स्पष्टतः वर्तते। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै ब्रह्मदेवं आत्मबुद्धि प्रकाशं मुक्षुर्वै शरणमहं प्रपद्ये। प्रथमतः वेदोपदेष्टा विष्णुः, यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै। इति प्रथमतः ब्रह्माणं सृष्टवान्, ब्रह्माणं सृष्ट्वा ब्रह्मा इति पुल्लिङ्गान्तं पदं चेत् चतुर्मुख ब्रह्मा इत्यर्थः, ब्रह्मा इति नपुंसकान्तं पदं चेत् तत् परमात्मवाचि, तत्र भेदः ज्ञेयः। अतः ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै इति प्रथमतः ब्रह्माणं उत्पाद्य अनन्तरं तस्मै वेदोपदेशं चकार। अतः वेदोपदेष्टा परमात्मा इति एकः पक्षः, वेदकर्ता परमात्मा इति अपरः पक्षः। तत्र फलतः उभयोर्मध्ये अधिकभेदो नास्ति इति अहं भावयामि, सविचारः इदानीं न प्रस्तुतः। परन्तु प्रथमः कविः, आदिकविः, सर्वापेक्षया आदिकविः कः चेत् परमात्मा। तस्य काव्यं किम् इति चेत् वेदः, अतः वेदाख्यमेव काव्यं, प्रथमं काव्यं लोके इति वैदिकसाहित्यविषये। लौकिकसाहित्यम् इति चेत् इति उच्यते चेत् तदानीम् अस्माभिः सर्वैः ज्ञायते रामायणमेव आदिकाव्यं, वाल्मीकिः आदिकविः। अस्य विषये अपि बहु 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 वक्तव्यमस्ति, सम्प्रति इदानीं न सः विषयः, ते विचाराः उच्यन्ते। कुतः चेत् विषयान्तरं भवति, यदि आसक्तिर्वर्तते तदानीं तस्मिंश्चित् अन्यस्मिन् दिने वदामि, भवन्तः कथयन्तु। एवञ्च काव्यस्य इतिहासं यदि वयं ज्ञातुं प्रभवामः तर्हि वाल्मीकिः आदिकविः, तस्य काव्यं रामायणम् आदिकाव्यम्, आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतम्। रामायणे एव अन्ते वर्तते, आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतम्। प्रथमतः प्रथमश्लोकः लौकिकसंस्कृते प्रथमश्लोकः वाल्मीकिना रचितः, अत्यन्त अद्भुतः श्लोकः। प्रच्छन्दादेवते ब्रह्मन् प्रवृत्तेयं स्वर सरस्वती इति साक्षात् चतुर्मुखब्रह्मा वदति वाल्मीकेः तादृशश्लोकविषये, यः तत्र यथा च आदिकवेः पुरा प्रौञ्चद्वन्द्वविवियोगोत्थः शोकश्लोकत्वमागतः इति तत्र ध्वन्यालोककारः आनन्दवर्धनः अत्यद्भुततया वदति। मानिषारप्रतिष्ठान्तम् अगमशाश्वती समाः यः क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् इति वदति। अतः आदिकाव्यं रामायणं, तदनु सृष्टं काव्यं महाभारताख्यं साक्षाद् व्यासेन कृतम्। अनन्तरं शतशः सहस्रशः कोटिशः लक्षशः कोटिशः काव्यानि नानाकविभिः ग्रथितानि इति काव्यविषये अस्माभिः ज्ञातव्याः अंशाः अत्यन्तसङ्क्षेपेण मया इदानीं प्रोक्ताः। तदुपरि रघुवंशकाव्यस्य किं वैशिष्ट्यं, कालिदासस्य किं वैशिष्ट्यम् इत्येते विचाराः तत्र पीठिकारूपेण अस्माभिः प्रथमतः ज्ञातव्याः भवन्ति। तेषां ज्ञाने एव रघुवंशकाव्यस्य एवं विशिष्य षष्ठसर्गस्य विद्या षष्ठसर्गे विद्यमानाः अत्यन्तसूक्ष्माः अंशाः अस्माभिः, सूक्ष्माः अंशाः अपि अस्माभिः सम्यक् रसयितुं शक्यन्ते। अतः तत्र पीठिकारूपेण इदानीं मया किञ्चित् संस्कृतसाहित्यविषये, काव्यविषये, काव्यप्रयोजनविषये केचन विषयाः एव अद्य मया प्रस्तुताः। तत्र अस्माकं भारतीयसंस्कृतौ इदं वैशिष्ट्यं वर्तते, तत्र सर्वस्यापि विषयस्य प्रतिपादनात् पूर्वं पीठिका इति, पीठिका इति शब्दस्य कोऽर्थः चेत् लोके वयं पीठम् अथवा पीठः इति शब्दं बहुधा श्रुतवन्तः। यथा इदानीम् एकम् अत्यन्तगौरवार्हं पुस्तकं, रामायणस्य पुस्तकम् अथवा भगवद्गीतायाः पुस्तकं, महाभारतस्य पुस्तकम्, इदं पुस्तकं कुत्रचित् निक्षेप्तव्यं चेत् भूमौ न निक्षिप्यते,
अपि तु एकं पीठं स्थापयित्वा तदुपरि क्षिप्यते अथवा तत्र भगवतः मूर्तिः भवतु मूर्तिर्वा भवतु पूज्यं यत्किमपि वस्तु भवति चेदपि तत् अस्माभिः एकस्य पीठस्य उपरि एव क्षिप्यते पीठं संस्थाप्य तदुपरि स तादृशपदार्थः तत्र स्थाप्यते तद्वत् इदानीं विद्यायाः ग्रहणं कीदृशं भवति इति चेत् विद्या अपि अत्यन्तश्रेष्ठवस्तुसदृशम् एतादृशवस्तुनः श्रेष्ठवस्तुनः स्थापनं कर्तव्यं चेत् पीठम् आवश्यकम् इदानीं विद्यायाः ग्रहणं कुत्र भवति अस्माकं मस्तिष्के भवति मस्तिष्के विद्यारूपपदार्थस्य स्थापनं कर्तव्यं चेत् तत्रापि एकपीठस्य स्थापनं कर्तव्यं कर्तव्यं तादृशपीठमेव पीठिका इति शब्देन उच्यते इति महताम् अभिप्रायः अतः पीठिकां विना किञ्चित् उच्यते चेत् तदानीं तत् तस्य वस्तुनः अवमाननं कृतमिव भवति तेन अस्माकं पापप्राप्तिः भवति तद्वदेव पीठिकामन्तरेण यदि अस्माभिः किञ्चित् निक्षिप्यते तदानीं तेन तादृशविषयस्य अवमाननं कृतमिव भवति अतः पीठिका सम्यक् स्थापनीया यथा एकस्य गृहस्य निर्माणं कर्तव्यं चेत् अस्माभिः किं क्रियते प्रायः तत्र पञ्च फैव् स्टोरीस् टेन् स्टोरीस् इति उच्यते टेन् फ्लोर्स् ट्वेण्टि फ्लोर्स् इति दि हैयर् यु वाण्ट् टु बिल्ड् दि बिल्डिङ्ग् दि स्ट्राङ्गर् दि फौण्डेशन् अतः तत्र प्रथमतः अस्माभिः तत्र बेस्मेण्ट् इति उच्यते फौण्डेशन् इति उच्यते तत्र अस्थिभा अस्थिवारम् इति तत्र तमिळ्भाषायाम् उच्यते द्राविडभाषायाम् उच्यते तद्वत् पीठिका प्रथमतः अत्यन्त दृढा भवेत् तादृशदृढपीठिका स्थापनानन्तरमेव विद्यायाः नाम तादृश वक्तव्यवस्तुनः स्थापनं कर्तव्यम् तद्दृष्ट्या अद्य काव्यं नाम किं काव्यप्रयोजनं नाम किं कविः कीदृशः भवेत् इतोपि वक्तव्याः अंशाः बहवः वर्तन्ते परन्तु अत्यन्तविस्तारः अपि न क्रियते पर अति अविस्तारः अपि न क्रियते अत्यन्तविस्तारः अपि न क्रियते अतः यावदावश्यकं यावत् औचित्यप्राप्तं तावदेव वक्तुम् इच्छामि अत्र अतः तत्र अद्यत्वे तावत् पीठिकारूपेण केचन विषयाः प्रतिपादिताः अग्रिमकक्षायां कालिदासस्य वैशिष्ट्यं कालिदासकाव्यानां वैशिष्ट्यं रघुवंशस्य वैशिष्ट्यम् इत्येवमादिकं वक्तुम् इच्छामि तदग्रिमकक्षायां तावत् श्लोकानां पठनं तेषां विवरणञ्च क्रियते एतादृशक्रमः भवताम् इष्टश्चेत् इदानीं मया यत् उक्तम् उच्यमानञ्च वर्तते एतत् सम्यक् भवद्भिः ज्ञायते चेत् भवतां प्रतिक्रियां कृपया इदानीमेव सूचयन्तु अथवा मया उच्यमानविषयेषु परिवर्तनम् आवश्यकं चेत् तदपि सूच्यताम् अथवा तत्र